ओम नमो ब्रह्मादिभ्यो ब्रह्म विद्या संप्रदाय कर्तृभ्यो नमो वंश ऋषिभ्यो नमो महद्भ्यो नमो गुरुभ्यः। गतेषु षट्सु दिनेषु वयं साक्षात् श्रुतेः विवरणं दृष्टवन्तः। यथा मया आरम्भदिने उक्तं भाराद्वयमस्ति, श्रुतिप्रस्थानं विवरणप्रस्थानम् इति। श्रुतिप्रस्थानं साक्षात् श्रुतेः अर्थं वदति। विवरणप्रस्थानं नाम विवरणं प्रक्रियाः सूचयति, प्रक्रियाणां सूचनं करोति। प्रक्रियाः अपि वेदान्तशास्त्रे प्रमुखाः एव। वयं तु साक्षात् श्रुतिमेव दृष्टवन्तः। इदानीम् अद्य अन्तिमं दिनम् इति कारणेन काञ्चित् एकां प्रक्रियां, वेदान्तशास्त्रे प्रक्रिया कथं कार्यं करोति, यत् चैतन्यम् इति यदस्ति तत् चैतन्यं कीदृशस्वरूपकं, तत्र ज्ञातव्यानि अन्यानि कार्याणि कानि इति काञ्चित् प्रक्रियां, कञ्चित् मार्गं निर्दिशति। एतत् वेदांत प्रक्रिया निरूपकं शास्त्रम्। अतः अद्य कञ्चित् कालं तस्य विषये किञ्चित् अध्ययनं कुर्मः। तत्पश्चात् एतावत्सु दिनेषु अस्माभिः अधीतायाः उपनिषदः कञ्चित् सारं दृष्ट्वा अवशिष्टेषु भागेषु के विषयाः निरूपिताः इत्यपि एतावता दृष्ट्वा अद्य वयं वेदान्तवर्गस्य परिपूर्तिं तथा कुर्मः इति मम विचारः। अतः भवन्तः किञ्चित् मम अनुसरणं कुर्वन्ति चेत् उच्यमानानां विषयाणाम् अवगमनं सरलं भवति। यतः प्रक्रिया नाम तथा अस्ति, किञ्चित् पृष्ठतः भाव्यम्, अनुसरणं करणीयं, तदा अवगमनम् अतीव सरलं, सोपानशः चैतन्यस्वरूप निर्णये साहाय्यकं च भवति। तत्र वेदांत परिभाषा इति ग्रन्थे प्रमाण चैतन्यस्य विषयावच्छिन्न चैतन्य अभेदः इति ब्रूमः इति काचित् पंक्तिः अस्ति। ज्ञानगत प्रत्यक्षत्वस्य प्रयोजनत्वं पृष्टं, विषयगत प्रत्यक्षत्वस्यापि प्रयोजकं पृष्टं। तत्र पंक्तिं पठामः, प्रमाण चैतन्यस्य विषयावच्छिन्न चैतन्य अभेदः इति। कारणम् अस्यैव शास्त्रस्य अयम् असाधारणः विषयः। तत्र काचन प्रक्रिया निरूप्यते। इतः परं यः पाठः सः अत्यन्तम् अवधेयः पाठः अस्ति। ईदृशी प्रक्रिया किमर्थं निरूप्यते इत्यपि ज्ञातव्यं। का इयं प्रक्रिया इति। तस्मात् प्रमाण चैतन्यस्य विषयावच्छिन्न चैतन्य अभेदः इति। तत्र शब्दद्वयं ज्ञातव्यम्, अवच्छेदकम् अवच्छिन्नम् इति। तस्य सामान्य अर्थः एवं भवति, यदुपयुज्य विषयस्य निरूपणं क्रियते तद् अवच्छेदकम्, यो विषयः तत्र निरूपितः भवति तत् अवच्छिन्नम् इति वयम् अवगन्तुं शक्नुमः। अत्र वारं वारं एतस्य शब्दस्य प्रयोगः भवति इति कारणेन आदौ एव तस्य अर्थः ज्ञातव्यः। तत्र शब्दद्वयमस्ति, प्रमाण चैतन्यं विषयावच्छिन्न चैतन्यम् इति। तयोः अभेदः यत्र भवति तत्र जायमानं ज्ञानं प्रत्यक्षं भवति इति उक्त्वा, तथा हि त्रिविधं चैतन्यम् इति एकं वाक्यं लिखति एषः ग्रन्थकारः। एकमेव अद्वितीयम् इत्येतदेव किल एतावता अद्वैत सिद्धान्तरीत्या विहितम्। चैतन्यानां भेदः कथम् उपपद्यते इति चेत्, विषय चैतन्यं विवरणम् अग्रे क्रियते। यत्त्वभङ्गः इति न मन्तव्यं। तस्याः श्रुतेः आशयः कथं संगच्छते इति चेत् तत्र न कोऽपि दोषः।
परमार्थतः चैतन्यम् एकम् इति किल श्रुतेरर्थः विवक्षणीयः। यतः अनेके जीवाः सन्ति, ईश्वरः वर्तते, जीवो वर्तते, एक एव जीवः इति न, अनेके जीवाः सन्ति। जीवः नाम चैतन्यमेव। जीवानां परस्परं भेदः अस्ति वा न वा? अस्ति इति वक्तव्यं। तर्हि एकमेव अद्वितीयं, वस्तुतः परमार्थतः एकमेव अद्वितीयं, व्यवहारतः अनेकानि चैतन्यानि कल्पयितुं शक्यन्ते। कल्पनं नाम उपाधिना कल्पनम् इति अर्थः। यथा अंतःकरणरूपं शरीररूपं वा उपाधिं स्वीकृत्य जीवात्मनां भेदः अस्माभिः निरूप्यते। तत्र उपाधौ विद्यमानं भेदम् उपधेये आरोप्य चैतन्यानां परस्पर भेदो निरूप्यते। उपाधिः नाम शरीरं, मनः, बुद्धिः, अंतःकरणम् इत्यादि। उपधेयम् इत्युक्ते यस्य उपरि एतस्य आरोपणं भवति चैतन्यम् इति अत्र अर्थः। अयम् औपाधिको भेदः इत्युच्यते। तथा च स्वाभाविकः भेदः, औपाधिकः भेदः इति द्विविधः। तत्र चैतन्यस्य तु स्वभावतो भेद एव नास्ति। किञ्चित् उपाधिं योजयित्वा यदा व्यवह्रियते तदा भेदः वर्तते। यथा जीवानां परस्परं भेदो निरूप्यते उपाधिमादाय, तावता अहम् अन्यः, त्वम् अन्यः, सः अन्यः इति अयं लोके व्यवहारः उपपादयितुं शक्यः इति स्थितौ चैतन्यस्य वास्तविकः भेदः नावश्यकः। चैतन्यस्य वास्तविको भेदो नास्ति इति वदति। एकमेवाद्वितीयम् इति श्रुतिः। तस्याः श्रुतेः कदापि विरोधः न कर्तव्यः। लोकव्यवहारः अपि उपपादनीयः। अस्माभिः निरूपणीयं चैतन्यम् एकमेव इति। लोकव्यवहारः अपि मनसि करणीयः। कथम् उपपद्यते इत्युक्ते लोके प्रतीयमानः यः चैतन्यभेदः सः सर्वोऽपि औपाधिकः, उपाधिना कल्पितः, न तु परमार्थतः विद्यते इत्यभिप्रायेण निरूपयितुं शक्यते इति। यथा तथा अत्रापि एवं प्रत्यक्षज्ञानं कथं भवति इति अस्माभिः निरूपणीयं। ज्ञानस्य प्रत्यक्षत्वं कदा भवति इति निरूपणीयं। तदा त्रिविधं चैतन्यम् इति परिकल्पनं कृतं। प्रकाश भवान् किञ्चित् अग्रे गतवान्, किञ्चित् पृष्ठतः बहु अग्रे गतवान्। त्रिविधं चैतन्यम् इति कथनमात्रेण एकमेवाद्वितीयम् इति श्रुतेः विरोधो न कृतः। वस्तुतः त्रिविधम् इति नोक्तम्, उपाधिमादाय त्रिविधम्। तदा हि त्रिविधं चैतन्यं, विषय चैतन्यं, किं नाम विषय चैतन्यं, किम प्रमाण चैतन्यम्। इतोपि किञ्चित् पृष्ठतः गच्छतु, भवान् अग्रे गतवान्। किं नाम प्रमातृ चैतन्यं। तत्र घटाद्यवच्छिन्न चैतन्यं विषय चैतन्यं। सर्वस्य अर्थमपि अहं वदामि। अंतःकरण वृत्त्यवच्छिन्नं चैतन्यं प्रमाण चैतन्यं, अंतःकरणावच्छिन्नं चैतन्यं प्रमातृ चैतन्यम् इति त्रिविधं चैतन्यं प्रथमतः कल्पनीयं प्रक्रिया निर्वाहार्थम्। श्रुतौ उच्यमानम् एकं चैतन्यं यदा घटाद्यवच्छिन्नं क्रियते, घटसम्बद्धं यदा क्रियते। क्रियते नाम किमपि न क्रियते। यदा घटः उत्पद्यते तदा तत् चैतन्यं घटावच्छिन्नं भवति। तदेकं चैतन्यं कल्प्यतां घटावच्छिन्नं चैतन्यं। वस्तुतः यः कोऽपि विषयः दृश्यरूपः यः जायते सः चैतन्ये अध्यस्तः सन्नेव जायते इत्येव अग्रे निरूप्यते। यत्किञ्चित् वस्तु चैतन्यात् भिन्नम् अस्मिन् प्रपञ्चे अस्ति इत्येव अस्य शास्त्रकारस्य तात्पर्यम्। एतत् प्रथमविषयः। द्वितीयम् अंतःकरण वृत्त्यवच्छिन्नं चैतन्यम्। अंतःकरण वृत्तिर्नाम कश्चन पदार्थः विद्यते। अस्माभिः श्रुतपूर्वः अपि स्यात्। अंतःकरणस्य परिणामः एवमेव सूचितम्। अंतःकरणं विषयाकारेण परिणमते इति सूचितम्। सः परिणामः वृत्तिः इति उच्यते। तर्हि अंतःकरणस्य वृत्तिर्वर्तते।
अंतःकरणस्य परिणाम विशेषः। अयं परिणाम विशेषः यदा चैतन्येन संबध्यते तदा तच्चैतन्यम् अंतःकरण वृत्त्यवच्छिन्नं चैतन्यम् इति व्यवहर्तुं शक्यते। अंतःकरणमेव द्विधा वर्तते। स्वरूपेण अंतःकरणं नाम एकम्, अंतःकरणस्य वृत्तिः इति अन्यत्। यद्यपि अंतःकरणस्य वृत्तिः अंतःकरणस्यैव परिणामः, तथापि अंतःकरणम् अंतःकरणवृत्तिः न, उभयमपि भिन्नम्। अंतःकरणस्य परिणामः अंतःकरणवृत्तिः। किञ्चित् जागरूकतया श्रोतव्यं, तदा क्रमेण अवगमनं भवति। द्विधा विभागं सम्पाद्य अंतःकरणेन अवच्छिन्नं चैतन्यम्, अंतःकरणवृत्त्या अवच्छिन्नं चैतन्यम् इति विभागः कृतः। अतः अंतःकरणवृत्त्यवच्छिन्नं चैतन्यं प्रमाणचैतन्यम्, अंतःकरणावच्छिन्नं चैतन्यं च प्रमातृचैतन्यम् इति व्यवह्रियते। इदं सर्वम् अग्रे निरूपणेन स्पष्टीभविष्यति। आदौ पङ्क्तेः अर्थं पठामः। वस्तुतया प्रपञ्चे सर्वं चैतन्येन सम्बद्धमेव वर्तते। चैतन्यं नाम सर्वस्य प्रपञ्चस्य अधिष्ठानभूतं परमार्थतः सत्यं। यत् चैतन्यं तदेव इदानीं चैतन्यशब्देन ग्राह्यम्। अनेन चैतन्येन सम्बद्धं सर्वस्य अस्य जगतः विभागः एव कर्तव्यः। विषयः इति अंतःकरणवृत्तिः इति अंतःकरणम् इति। चैतन्यमेव एतस्य सर्वस्य आधारभूतं कार्यं। तदुपरि विद्यमानं एतद् कार्यत्रयं प्रपञ्चस्य रचनां करोति। सर्वं जगदन्तर्गतमेव। इदं सर्वं चैतन्येन सम्बद्धमेव अस्ति। विषयसम्बद्धत्वेन यदा चैतन्यं व्यवह्रियते तदा विषयचैतन्यमिति, अंतःकरणवृत्तिसम्बद्धत्वेन यदा चैतन्यं व्यवह्रियते तदा अंतःकरणवृत्तिचैतन्यमिति, अंतःकरणसम्बद्धत्वेन यदा चैतन्यं व्यवह्रियते तदा अंतःकरणचैतन्यमिति च इमाः संज्ञाः प्रथमतः सम्यक् बुद्धौ स्थापनीयाः। इदं स्वयमेव अत्र पुरतः भवन्तः स्लैड् पश्यन्ति। तत्र ग्रन्थकारः एकं रूपकं प्रदर्श्य निरूपयति, विवृणोति। अंतःकरणवृत्तिर्नाम का इति। तत्र यथा तडागोदकं छिद्रान् निर्गत्य कुल्यात्मना केदारान् प्रविश्य तद्वदेव चतुष्कोणाद्याकारं भवति, तथा तैजसम् अंतःकरणमपि चक्षुरादिद्वारा निर्गत्य घटादि विषयदेशं गत्वा घटादि विषयाकारेण परिणमते। स एव परिणामो वृत्तिरित्युच्यते। पंक्तिः स्पष्टा, अर्थमपि ज्ञातुं शक्नुमः। तथापि किञ्चित् विवरणम् अहं करोमि। यथा तडागे विद्यमानम् उदकं जलं रन्ध्रान् निर्गत्य छिद्रान् निर्गत्य कुल्यात्मना केदारान् प्रविश्य, केदारः नाम क्षेत्रं यत्र व्रीहिः निष्पद्यते सः केदारः, तत्र गच्छति। कुल्यात्मना, लघु कुल्या नाम लघु जल स्रोतः, लघु जल आशयः। एवं कुल्यात्मना तद्वदेव चतुष्कोणाद्याकारं भवति। चतुष्कोण रूपेण, चतुष्कोणं नाम स्क्वायर, चतुरं चतुष्कोण रूपेण केदार प्रदेशः विभक्तः भवति। जलमपि एवमेव चतुष्कोणाकारं प्राप्नोति। तथा तद्वदेव तैजसम् अंतःकरणमपि, तेजो विकारः इत्युक्तम्। अंतःकरण विषये तस्य विवरणं किञ्चित् अग्रे अहं करिष्यामि। अंतःकरणस्य तेजस्त्वं कथम् इति। तैजसम् अंतःकरणमपि चक्षुरादिद्वारा निर्गत्य बहिरागत्य घटादि विषयदेशं गत्वा, इदानीं चिन्त्यतां पुस्तकम् इति चेत् पुस्तकं चक्षुः संयुक्तं भवति। पुस्तकेन सह चक्षुः संयोगो जातः। इदानीं येन इन्द्रियेण संयोगो जातः तद् इन्द्रियद्वारा अंतःकरणमपि बहिरागत्य पुस्तकरूपेण परिणमते। एषः कश्चन विषयः अस्ति। एवं भवति वा इत्युक्ते भवति। अंतःकरणस्य रूपं नास्ति, परिणमते चेदपि भवता द्रष्टुं न शक्यते। चक्षुषः सन्निकर्षो दृश्यते वा? न दृश्यते।
सन्निकर्षः अस्ति इति अनुमीयते, सन्निकर्षः न प्रत्यक्षः। इन्द्रिय विषययोः सम्बन्धः यथा कल्प्यते तथा अंतःकरणस्यापि विषयेण सह साक्षात् सम्बन्धः वर्तते इत्येव कल्प्यते। घटादि विषयदेशं गत्वा घटादि विषयाकारेण परिणमते, स एव परिणामः वृत्तिरित्युच्यते। अस्यैव अंतःकरण वृत्तिः इति काचन संज्ञा दीयते। अंतःकरण वृत्ति इति आरम्भदिने अपि कार्तिकेय महोदय पृष्टवान्, तस्य किञ्चित् विवरणमपि करोमि इति मम मतम्। एकं कार्यम् अत्र अवगन्तव्यम्, नैयायिक प्रक्रियातः वेदांत प्रक्रियायां किं वैलक्षण्यं जातम् इत्युक्ते, प्रकाश किञ्चित् अग्रे गच्छतु, भवान् यथा गतवान् तत् सम्यक् आसीत्। नैयायिक प्रक्रियायाम् एका प्रक्रिया उच्यते, आत्मा मनसा संयुज्यते, मनः इन्द्रियेण, इन्द्रियम् अर्थेन, तदनन्तरं प्रत्यक्षम् इति क्रमः। एवमेव प्रत्यक्षक्रमः कथं भवति? आत्मा मनसा सह संयुक्तः भवति, अनन्तरं मनः इन्द्रियेण सह संयुक्तं भवति, इन्द्रियम् अर्थेन सह संयुक्तं भवति, अनन्तरं प्रत्यक्षं जायते। आत्मनः सम्बन्धः वर्तते, समीचीनं। मनसः इन्द्रिय सम्बन्धः अपेक्ष्यते, इन्द्रिय विषययोः सम्बन्धः अपेक्ष्यते, अस्माकमपि अपेक्ष्यते। तर्हि अत्र यन्नोक्तं तदत्र अपेक्षितं। किम् अपेक्षितम् इत्युक्ते मनसोऽपि विषयेण सह साक्षात् सम्बन्धः अपेक्ष्यते। एतदेव वेदान्तमते वैशिष्ट्यम्। अंतःकरणं नाम किम्? अंतःकरणं नाम मनः एव। नैयायिकमते अंतःकरणं नाम द्रव्यम्, अत्रापि तथैव। परिणामं प्राप्तुम् अस्य सामर्थ्यम् अस्ति। इदम् अंतःकरणम् इन्द्रियद्वारा बहिरागत्य परिणामं प्राप्य विषयाकारेण परिणामं प्राप्नोति। कः अर्थः? यथा इन्द्रिय विषययोः सम्बन्धः अङ्गीकृतः, एवमेव मनसः अपि विषयेण सह सम्बन्धः साक्षादेव अङ्गीकृतः, संयोगसम्बन्धः। यतः अत्र एकं वाक्यं भवन्तः द्रष्टुं शक्नुवन्ति, अन्यत्र मना अभूवं नापश्यम्। इमम् अनुभवं श्रुतिरेव अनुवदति। इत्युक्ते विषयम् एवं पश्यन्नपि न पश्यामि इति कदाचित् अनुभवः। किम् इन्द्रिय सन्निकर्षः नासीद् वा? आसीत्। इन्द्रिय सन्निकर्षो जातः। तत्र विषयदेशे आलोक संयोगोऽपि अस्ति। तथापि कदाचित् मनसः असम्बन्ध कारणेन विषयः मया न दृष्टः इति कदाचित् जनाः वदन्ति। मनः अन्यत्र आसक्तम् आसीत्, तस्मात् न दृष्टः इति भवति। इन्द्रिय विषय सम्बन्धमात्रं न पर्याप्तम्, अतः मनसोऽपि विषयेण सह सम्बन्धः अपेक्ष्यते इति वेदान्तमतस्य एषः निर्णयः। कः? केवलम् इन्द्रियं सम्बद्धं न भवति, मनः अपि साक्षात् वृत्तिरूपं प्राप्य विषयदेशं गच्छति। तत्र मनः इन्द्रिय सन्निकर्षो मा भूत् इति नैयायिकाः वदेयुः। अस्माकं प्रत्यक्ष प्रक्रिया रीत्या मनसः उपयोगः अत्यधिकतया कल्पितः। नैयायिक मतापेक्षया ततोपि अधिकः उपयोगः वेदान्तमते मनसः स्वीकृतः। यतः मनसो वृत्तिः सा एव इदानीं ज्ञानस्वरूपे प्रविष्टा अस्ति। इदम् अग्रे भविष्यति स्पष्टम्। इयं वृत्तिः ज्ञानस्वरूपे प्रविष्टा अस्ति। नैयायिक मते ज्ञानं नाम आत्मनि जायमानः कश्चन गुणः। ज्ञानस्य स्वरूपे मनः प्रविष्टं वा? नास्ति। मनोवृत्तिः इति किञ्चित् अस्ति वा? तदपि न। अहम् इदानीं नैयायिकानां मतं वदामि। अनुरूपं तत् तेषां मते मनः नाम किञ्चित् अनुरूपं भवति चेत् तस्य परिणामो न भवति। अस्माकं मते तु मनसः तु तादृशं रूपं स्वीकृतं यत् सावयवं परिणामयोग्यं च स्वीकृतम्। इदं च मनः परिणामं प्राप्य विषयदेशे यदा तिष्ठति तस्मिन् चैतन्ये प्रत्यक्षप्रमा च अत्र चैतन्यमेव इति अत्र दर्शितं। केवलं चैतन्यं प्रत्यक्षप्रमा इत्युच्यते भवता, तस्य इन्द्रियजन्यत्वं नास्ति किल? सत्यं। तथापि वृत्त्यवच्छिन्नं चैतन्यम् इति मया उच्यते। वृत्त्यवच्छिन्नं चैतन्यम् इत्येव अभिप्रायः। तर्हि वृत्तिं योजयित्वा एव ज्ञानपदार्थाः निर्वक्तव्याः। ज्ञानम् इति शब्दस्य वाच्यार्थः केवलं चैतन्यं न, किन्तु वृत्त्यवच्छिन्नं चैतन्यं। यदा कदापि वयं ज्ञानम् इति शब्दं स्वीकुर्मः, चैतन्यम् इति शब्दं स्वीकुर्मः, वृत्त्यवच्छिन्न चैतन्यमेव अस्माभिः ग्राह्यं, न तु शुद्धं चैतन्यं। यतः शुद्धं चैतन्यं
न कर्तृ न भोक्तृ न किंचित विकारी, अतः वृत्त्यवच्छिन्नं चैतन्यमेव अस्माभिः ग्राह्यं, तस्यैव जन्यत्वम् अस्ति, प्रमाणानां ज्ञानजनने उपयोगः, तस्मात् ज्ञानस्य स्वरूपे मनः प्रविष्टं वा इत्युक्ते आत्ममनस्संयोगः ज्ञानं प्रति असमवायि कारणम् इति स्वीकृतम्। अत्र तु तथा न, अनुरूपं खलु तस्मिन् अस्ति, एतस्य परिणामः न सम्भवति। अस्माकं मते तु मनसस्तु तादृशं रूपं तत् सावयवं परिणामयोग्यं रूपं स्वीकरोति। एतद् बहु मुख्यं। मनः सावयवं परिणामयोग्यम्। इदं च मनः परिणामं प्राप्य विषयदेशे यदा तिष्ठति तदा तैजसम् अन्तःकरणम् इति पूर्वमेकवाक्यं प्रयुक्तम्। मनः स्वच्छ विरल तैजस द्रव्यम् इति वर्णितम्। व्याख्याने लिखितमस्ति, वेदांत परिभाषा व्याख्याने, स्वच्छम् इति मनसः स्वभावः। स्वच्छं नाम किं? शुद्धं। शुद्धं नाम प्रतिबिंब ग्रहण समर्थं। तदेव अत्र स्वच्छ शब्देन गृह्यते। अत्र शुद्ध शब्दः त्यज्यताम्, स्वच्छ शब्दं गृह्णीमः। मनसः स्वच्छत्वं। दर्पणे प्रतिबिंबः दृश्यते, भित्त्यां तु न दृश्यते। भित्तिः स्वच्छ पदार्थो न, मनोवृत्त्यवच्छिन्नं चैतन्यम् इति खलु ज्ञानम् इति उक्तवन्तः। केवलं चैतन्यं न, मनोवृत्त्यवच्छिन्नं चैतन्यं। मनोवृत्तिः किं करोति इत्युक्ते चैतन्यस्य प्रतिबिम्बं गृह्णाति। एतत् प्रथमदिने वयं बिम्ब प्रतिबिम्बवादः इत्यत्र वयं एतस्मिन् विषये विचारं कृतवन्तः। बिम्बं किं, प्रतिबिम्बं किं। मनः स्वच्छम् इति कृत्वा मनोवृत्तयः अपि स्वच्छाः। सः स्वभावः मनोवृत्तीनामपि अस्ति इत्यतः। तस्मात् मनोवृत्तिषु किं भवति? चैतन्यस्य प्रतिबिम्बो भवति इति निरूपणीयम्। अपि च द्वितीयः गुणः अत्र भवद्भिः द्रष्टुं शक्यते, विरलम्। विरलम् इति द्वितीयं विशेषणं तस्य दत्तम्। अतिशीघ्रं गमनसमर्थम् इति अर्थः। अतिशीघ्रं गमनसमर्थम्। प्रत्यक्ष प्रक्रियायां समीपस्थं वा दूरस्थं वा वस्तु प्रत्यक्षीक्रियते तदा सः अंतःकरणस्य परिणाम एव खलु इति वक्तव्यम्। अंतःकरणं विषयदेशं गच्छति वा? तदा एकः प्रश्नः आगच्छति। इदानीम् अत्यन्तं दूरे सूर्यः वर्तते, चन्द्रः वर्तते, नक्षत्राणि सन्ति, तत्सर्वं वयं प्रत्यक्षतया पश्यामः। क्षणमात्रेण यदा नेत्रम् उद्घाटितं, चक्षुः उद्घाटितं भवति, तावत् दूरम् अंतःकरणं कथं गच्छति इत्युक्ते गच्छति। कथं गच्छति इत्युक्ते तस्य स्वभावः विरलं द्रव्यम्। तत् अवयवानां यथा योग्यं परिणामं कर्तुं समर्थम्, अपेक्षितरीत्या परिणामं प्राप्तुं समर्थं द्रव्यम् इति कृत्वा तस्य नाम विरलम्। अतिशीघ्रं गमनसमर्थम्। तत्र इदानीं चिन्त्यताम्, एतत् पुस्तकमस्ति, एतत् पुस्तकं कठिनं द्रव्यं, तस्य परिणामः कर्तुं न शक्यते। जलं यत्र स्थाप्यते तत्रत्यम् आकारं प्राप्नोति। यदि चषके स्थाप्यते चषकाकारं प्राप्नोति, पात्रे स्थाप्यते पात्राकारं प्राप्नोति। तस्य कारणं जलं विरलं द्रव्यम्। एतदेव विरलत्वं नाम अपेक्षितरूप प्राप्ति योग्यम् इति। दूरदेश गमनादि योग्यम्, एतद्वयमपि अस्ति। विरलम् इत्यत्र अतिशीघ्र गमनसमर्थम् इति एकः अर्थः, अपेक्षितरूप प्राप्ति योग्यम् इत्यपि अन्यः अर्थः स्वीक्रियते। इतः परं तृतीयमस्ति तैजसम्। तेजः किं करोति इत्युक्ते तेजः तमः निवारयति, अज्ञानं निवारयति। तद्वत् मनः अपि अज्ञानं निवर्तयति। तत्सर्वं वेदांत संप्रदायानुसारेण वक्तव्यमस्ति। अनेके अंशाः तत्र न निरूपिताः अस्मिन् ग्रन्थे। एवं क्रमेण बह्व्यः प्रक्रियाः निरूपिताः। वयं केवलम् इदानीं चैतन्यम् एतस्मिन् विषये एव स्वीकुर्मः। अतः तत्र अज्ञानं निवर्तनीयं। मनोवृत्तिः किं करोति इत्युक्ते अज्ञानं निवर्तयति इत्येका प्रक्रिया। विषये विद्यमानम् अज्ञानं निवर्तनीयम्। तर्हि तैजसम् इति तदर्थम् उक्तम्। केवलं तत्र तेजो मात्रस्य परिणामः इति अर्थः न। मनः वस्तुतया पांचभौतिकमेव।
केवलस्य तेजोभूतस्य परिणामः मनः इति केचन मन्यन्ते, भ्रान्तिं प्राप्नुवन्ति। तथा न, मनः तु पञ्चभूतैः निर्मितमेव। अपञ्चीकृतैः पञ्चभिर्भूतैः मनः जायते। अग्रे सृष्टिप्रक्रियायाम् एतस्य सर्वस्य वर्णनं क्रियते। श्रुतावपि कथं सृष्टिः जाता इति क्रमे एतत् सर्वम् अन्तर्भवति। केवलं तेजोभूतस्य परिणामः इति न, पञ्चानां भूतानां कार्यमेव मनः, न तेजसः कार्यमेव तैजसम् इति एकम् उपमानम् इव उक्तम्। यथा तेजः तमो नाशयति तथा अज्ञाननिवर्तन सामर्थ्यम् अस्ति। विरलं नाम शीघ्रगमनसमर्थम्, अपेक्षितरूपेण परिणामं प्राप्तुं समर्थं, स्वच्छम् इत्युक्ते वयं पूर्वं दृष्टवन्तः प्रतिबिम्बग्रहण समर्थम्। एतादृश सामर्थ्ययुक्तं मनो नाम द्रव्यम् अस्माभिः कल्प्यते। यथा एते गुणाः सन्ति मनसः, तत् सर्वं मनोवृत्तीनामपि अस्ति। तस्मात् मनोवृत्तयः अज्ञानं नाशयन्ति। एतत् सर्वं निरूपयिष्यते। इदानीं पश्यन्तु, एका रूपककल्पना अत्र कृता। अस्मान् बोधयितुम् आचार्यः रूपकं प्रकल्प्य उपदिशति। एतैः उक्तम् इत्येव अस्य मूलग्रन्थे, एतस्य वेदान्तपरिभाषा ग्रन्थस्य मूलग्रन्थः विवरणम् इति मूलग्रन्थः। पञ्चपादिका विवरणं, पञ्चपादिका इति पद्मपादाचार्यैः विरचितग्रन्थस्य व्याख्यानं प्रकाशात्मयतिः इति कश्चन महान्, सः विवरणग्रन्थस्य विवरणग्रन्थं रचितवान्। तत्र सः एतत् वर्णयति। तडागोदकं छिद्रान् निर्गत्य कुल्यात्मना केदारान् प्रविश्य तद्वदेव चतुष्कोणाद्याकारं भवति। अत्र उपमानं कथं कृतं? तडागोदकं, तत् स्थाने अन्तःकरणं वर्तते। छिद्रान् निर्गत्य, छिद्रस्य स्थाने इन्द्रियमस्ति। अन्तःकरणम् इन्द्रियद्वारा निर्गत्य कुल्यात्मना केदारान् प्रविश्य वृत्तिरूपेण विषयदेशं गत्वा। केदारान् प्रविश्य इत्युक्ते केदारस्थाने अस्ति विषयः। प्रकाश पुनः तदेकवारं दर्शयतु। केदारान् प्रविश्य उदकस्थाने वर्तते मनः। अतः पुनः वदामि, तडागोदकं मनः, छिद्रम् इन्द्रियं, कुल्या अन्तःकरणवृत्तिः, केदारः विषयः। एवं रूपेण परिकल्पना अत्र कृता। अस्तु, तद्वदेव चतुष्कोणाद्याकारं भवति। तथा तैजसम् अन्तःकरणमपि चक्षुरादिद्वारा निर्गत्य घटादिविषयदेशं गत्वा घटादिविषयाकारेण परिणमते। एवञ्च इन्द्रियेण विषयसम्बन्धः प्राप्तश्चेत् मात्रं न पर्याप्तं, किन्तु मनसापि तत्र गन्तव्यं, विषयदेशं प्रति मनसापि गन्तव्यम् इति वेदान्तमतनयः इत्यनेन निरूपितं भवति। मनोपि तत्र गच्छति इत्यस्माभिः प्रत्यक्षीक्रियते। तर्हि एकः प्रश्नः आगच्छेत्, यदि मनः इतः गतं तर्हि अत्र मनो न स्यात्। यदि अत्र मनः न भवति तर्हि अहं जीवात्मा एव न भवामि। जीवात्मा नाम कः? मनोवच्छिन्न चैतन्यं जीवात्मा। प्रमाता प्रमातृचैतन्यम् इत्युक्तं खलु। प्रमाता अस्ति जीवः। इतः मनः सर्वात्मना विषयात्मना तत्र गतं चेत् अत्र मनः नास्ति। तस्मात् मम जीवत्वं गतम्। इतः बहिर्गतं चेत् शरीरं घटतुल्यमेव। मनः अन्तः विद्यते इति कृत्वा खलु एतत् चेतनशरीरम् इति उच्यते। यदि बहिर्गच्छति तर्हि मरणमेव। इत्युक्ते समाधानं वक्तव्यं, मनः गच्छति इत्युक्ते मनः सर्वात्मना शरीरं त्यक्त्वा गच्छति इति न। मनसस्तु अनेके अवयवाः सन्ति इति पूर्वमेव उक्तम्। मनः स्वकीयेन विषयेण इति न। संकोचं प्राप्य केवलं पुरीतन्नाडीं प्रवेष्टुं शक्नोति। विरलत्वम् इत्येकः गुणः वर्तते इति पूर्वम् उक्तम्। मनसः गुणः विरलत्वम्। मनसि विरलत्वम् इति गुणः इत्यतः मनः अपेक्षानुसारं शरीरे पूर्णतया व्याप्य शरीरं व्याप्यापि स्थातुं प्रभवति। संकोचं प्राप्य केवलं हृदये अवस्थितं मनः इत्यपि भवति। ज्ञानिनामपि सा स्थितिः, सुषुप्तावपि अस्माकं सर्वेषामपि सा स्थितिः। यदा इच्छति तदा मनः
हृदय कुहरं प्रविशति यदा इच्छति तदा मनः बहिर्गच्छति एवं निरूपयितुं शक्यते। तस्मात् मनसः नियतम् एकं परिमाणं मध्यम परिमाणम् इति वयं वदामः। अणुपरिमाणम् इति नैयायिकाः वदन्ति। अणुरपि न विभुरपि न अपेक्षानुसारेण परिणामः, तत्र मध्यम परिणामः, परिच्छिन्नं मध्यम परिमाणं मनः प्राप्नोति। नैयायिकमते अणुपरिमाणम् इति उच्यते। तस्मात् मनः किं करोति? परिणामं प्राप्य यदा विषयदेशं गच्छति तदा मनसः एकम् अग्रं विषये भवति, अन्यदग्रं शरीरे अस्ति। तस्मात् शरीरं त्यक्त्वा बहिर्गच्छति इति न, शरीरे अन्तः स्थित्वा एव मनसः एकदेशः विषयं प्रति गच्छति इति कल्प्यते, न तत्र कोऽपि दोषः। अत्र अन्येकः विषयः, इदं मूर्तद्रव्यम् इत्यपि अस्माभिः न स्वीकरणीयं। कठिनद्रव्यम् इति न, क्षम्यतां, मूर्तद्रव्यं तत् कठिनं द्रव्यं न। कठिनद्रव्यं चेत् चक्षुर्द्वारा मनः बहिर्गच्छति चेत् चक्षुषः भङ्गः भवति वा इत्यादि प्रश्नाः सम्भवन्ति। अस्थाने एते प्रश्नाः तथा अनुभव अभावात्। लोकरीत्या तत् पाषाणवत् किमपि दृढं वस्तु, कठिनं वस्तु न। मनः मूर्तद्रव्यं, किन्तु न कठिनद्रव्यं, स्वच्छं विरलं तैजसं द्रव्यं। तस्य एकम् अग्रम् अत्र वर्तते, अन्यदग्रं विषये वर्तते। तस्य सर्वांशेन बहिर्गमनं न जातम्। एकः अवयवः मात्रं परिणामं प्राप्य विषयदेशं प्रति गतः, तेन कोऽपि दोषः न। अन्येपि केचन विशेषाः तत्र वक्तव्याः भवन्ति। तत्र तत्र उच्यते, युगपत् वक्तुं न शक्यते। यतः पूर्वं मया उक्तं, मनसः कामः, सङ्कल्पः, विचिकित्सा इत्येते परिणामाः सन्ति इति उक्तम्। एतादृश स्वभावः अस्ति इति इदानीं निरूपितं। मनसः स्वभावः एतादृशः इति निरूपितम्। प्रत्यक्षज्ञानस्य लक्षणम् उक्तं। तत् कथम्? अनेन प्रत्यक्षज्ञानस्य लक्षणं कथं निरूपितम् इति चेत्, प्रमाणचैतन्यस्य विषयावच्छिन्न चैतन्य अभेदः, तदेव लक्षणं। वस्तुतः एताः कथाः किमर्थम् उच्यन्ते इत्युक्ते, लक्षणसमन्वयकरणार्थमेव एवं कथा, न केवलं कथाकथनेन लाभः न, लक्षणसमन्वयः करणीयः। तत्र अन्तःकरणवृत्त्यवच्छिन्नं चैतन्यं प्रमाणचैतन्यम्, अंतःकरणावच्छिन्न चैतन्यं प्रमातृचैतन्यं, विषयावच्छिन्न चैतन्यं प्रमेय चैतन्यम् इति च उक्तम्। इतोपि किञ्चित्, घटाद्यवच्छिन्नं चैतन्यं विषय चैतन्यम् इति। तस्य कः अर्थः इति चेत्, अद्वैत सिद्धान्तानुसारेण प्रपञ्चस्य मिथ्यात्वं स्वीकृतम्। मिथ्यात्वम् इत्यस्य कोऽर्थः? आरोपितम् इति अर्थः, अध्यस्तम् इति अर्थः, अविद्यया अध्यस्तम् इति अर्थः। कुत्र अध्यस्तम् इति चेत्, यद् वस्तुगत्या वर्तते तत्र अध्यस्तम्, परमार्थतः यद् वर्तते तत्र अध्यस्तम् इति वक्तव्यम्। परमार्थतः किं वर्तते? परमार्थतः चैतन्यमेव अद्वितीयं वर्तते। तस्मिन् चैतन्ये अस्ति सर्वोऽपि प्रपञ्चः। एषः दृश्यमानः प्रपञ्चः कुत्र आरोपितः? चैतन्ये आरोपितः। तदादाय किं कर्तव्यं? यो यो विषयः चैतन्ये अध्यस्तः तत् चैतन्यम् अस्माभिः पृथक् कर्तव्यं कल्पनया। वास्तविकं पृथक्करणं न, वास्तविकं पृथक्करणं कर्तुं न प्रभवामः। स्वप्नवत् कल्पना क्रियते इत्यपि न, सा कल्पना अस्ति व्यावहारिकी कल्पना, प्रातिभासिकी कल्पना न। एतत् लोकसत्यसिद्धम्। चैतन्यम् अनेकविधम् इति लोकसत्यम्, प्रातिभासिक भ्रमः न। इदानीं शुक्तौ रजतत्वं प्रातिभासिकम्, रज्जौ सर्पः प्रातिभासिकः, किन्तु अत्र यदि निरूप्यते तन्न प्रातिभासिकम् अपि तु व्यावहारिकमेव। तथा च यस्मिन् चैतन्ये यो विषयः अध्यस्तः तत् चैतन्यं तन्नाम्ना व्यवह्रियते। इदानीं यस्मिन् चैतन्ये घटः अध्यस्तः तत् चैतन्यं घटावच्छिन्नं चैतन्यम्, यस्मिन् चैतन्ये पटः अध्यस्तः
तच्चैतन्यं पटावच्छिन्नं चैतन्यम्। यस्मिन् चैतन्ये मनुष्यः अध्यस्तः तच्चैतन्यं मनुष्यावच्छिन्नं चैतन्यम्। एवं सर्वोऽपि दृश्यपदार्थः चैतन्ये अध्यस्तः। कदा अध्यस्तः? अत्र लिखितं यद् उत्पद्यते तत् चैतन्ये अध्यस्तं सदैव उत्पद्यते। यदा उत्पद्यते तदा अध्यस्तं सदैव उत्पद्यते। उत्पन्नं तदनन्तरम् अध्यस्तम् एवं न अनध्यस्त रूपेण स्थितिः अस्ति चेत् तस्य सत्यत्वं स्यात्, अद्वैत श्रुतेरपि भङ्गो भवति। तस्मात् अनध्यस्तः कश्चन विषयः नाङ्गीकर्तव्यः अस्माभिः। अध्यासं विना विषयस्य स्वरूपं नाङ्गीकर्तव्यं। तथा च विषयः उत्पद्यमानः चैतन्ये अध्यस्तः सन्नेव उत्पद्यते, नो चेत् न उत्पद्यते। शशशृङ्गम् अस्ति, शशशृङ्गम् उत्पद्यते वा? नोत्पद्यते। यद् उत्पद्यते तत् चैतन्ये अध्यस्तं प्राप्यैव, अध्यासं प्राप्यैव उत्पद्यते। तथा च यो यः विषयः चैतन्ये अध्यस्तः तत् चैतन्यं तद्विषयेण अवच्छिन्नं, तद्विषयावच्छिन्न चैतन्यं, घटावच्छिन्न चैतन्यं, पुस्तकावच्छिन्न चैतन्यम्। एवं रूपेण लोके विद्यमानं सर्वमपि चैतन्य स्वरूपमेव इति निरूपयितुं ग्रन्थकारः वेदान्तशास्त्रं प्रवर्तते। तदेव उक्तं तत्र घटाद्यवच्छिन्न चैतन्यं विषय चैतन्यम्, इतः परम् अन्तःकरणवृत्त्यवच्छिन्नं चैतन्यं प्रमाण चैतन्यं। तत्पूर्वं निरूपयितुं न शक्यते। प्रथमतः अन्तःकरणवृत्तिर्नाम का इति निरूप्य पृष्ठतः पुनः वक्तव्यम्, अनन्तरं तात्पर्यं वक्तव्यम्। अत्यन्तं श्रद्धया भाव्यम्। अन्तःकरणवृत्त्यवच्छिन्नं चैतन्यं प्रमाण चैतन्यम्। अन्तःकरणवृत्तिर्नाम कश्चन बाह्यपदार्थः, अन्तःकरणस्य परिणामः। वस्तुतया यदा वृत्तिः उत्पद्यते तदा चैतन्ये अध्यस्तः सन्नेव उत्पद्यते इति पूर्वमुक्तम्। एतस्मात् अन्तःकरणवृत्तिः यस्मिन् चैतन्ये अध्यस्ता वर्तते तच्चैतन्यम् अन्तःकरणवृत्त्यवच्छिन्नं चैतन्यम्। अनन्तरम् अन्तःकरण अवच्छिन्न चैतन्यम् इति तृतीयम्। तत् किम्? अन्तःकरणमेव स्वयं यस्मिन् चैतन्ये अध्यस्तमस्ति तच्चैतन्यम् अन्तःकरण अवच्छिन्न चैतन्यम्। तदपि जातम्। इदानीं पदत्रयं प्रमाण चैतन्यं, प्रमातृ चैतन्यं, प्रमेय चैतन्यम्। विषयः यस्मिन् चैतन्ये अध्यस्तः तच्चैतन्यं विषय चैतन्यम् इति उक्तं। ततोपि एकं नाम अस्ति प्रमेय चैतन्यम्। प्रमेयम् इत्युक्ते प्रमायाः विषयभूतम्। प्रमायाः विषयः प्रमेयम्। एतत् सर्वं वयं सामान्यतया जानीमः। विषयः इत्यर्थः। प्रमेय चैतन्यम् इत्यपि एका संज्ञा अस्माभिः उपयुज्यते। अनन्तरं प्रमाण चैतन्यम्। तत् किम्? प्रमाण शब्दः सामान्यतया न्यायशास्त्रे येन प्रमा जायते तत् प्रमाणम्। इन्द्रियं प्रमाणं, तथा च चक्षुरिन्द्रियं प्रमाणं, श्रोत्रेन्द्रियं प्रमाणं। तादृश चतुरिन्द्रियावच्छिन्नं चैतन्यम् इति अर्थः न स्वीकरणीयः। प्रमाणं नाम अत्र चक्षुरादिकं श्रोत्रादिकं न, प्रमाणम् इति शब्दस्य अर्थः प्रमा इत्यर्थः। प्रामाण्यवादः, ज्ञानप्रामाण्यं, प्रमाणत्वम्। सामान्यतया ल्युडन्त शब्दाः यत्र उपयुज्यन्ते भावार्थे स्वीक्रियते चेत् प्रमाण शब्दस्य अर्थः प्रमा, ज्ञानम् इति अर्थः। करणार्थे स्वीक्रियते चेत् प्रमीयते अनेन इति प्रमाणम् इत्यर्थो भवति। एते लुडन्त शब्दाः तत्र तत्र भावार्थे उपयुज्यन्ते, तत्र कोऽपि दोषः नास्ति। अतः प्रमाण शब्दम् अत्र प्रमा इति अर्थे उपयुज्यते। प्रमाणम् इत्युक्ते प्रमाकरणं न उच्यते, अपि तु प्रमाण चैतन्यम् इत्य प्रमा इत्येव अर्थः। अन्तःकरणवृत्त्यवच्छिन्नं चैतन्यं प्रमाण चैतन्यम्। इयं प्रमा भवति वा इत्युक्ते भवति। पूर्वमेव निरूपितं, स्मर्यताम्। अन्तःकरणस्य प्रत्यक्ष ज्ञानस्थले कतिविधाः उपयोगाः भवन्ति यदा निरूपितं तदा अन्तःकरणं वृत्तिरूपेण परिणामं प्राप्य ज्ञानस्वरूपं प्रविशति। वृत्त्यवच्छिन्नं चैतन्यं ज्ञानं नाम अस्माकं मते केवल चैतन्यं न, मनसा प्रमाणेन जायते। तर्हि प्रमाणेन जायमानं ज्ञानं किम्? वृत्त्यवच्छिन्न चैतन्यम् इति वक्तव्यम्। तर्हि
वृत्त्यवच्छिन्न चैतन्यं ज्ञानपदार्थः। तर्हि ज्ञानस्वरूपे वृत्तिः प्रविष्टा खलु। वृत्तिर्नाम अंतःकरणस्य परिणामः। वृत्त्यवच्छिन्नं चैतन्यमेव अस्माभिः प्रमाणेन जायमाना प्रमा इत्युच्यते। प्रमाणेन प्रमा जायते इत्यस्य कोऽर्थः? वृत्त्यवच्छिन्नं चैतन्यं जायते इति अर्थः। अत्र प्रमातृ चैतन्यम् इति एकमपि अस्ति। प्रमाता इत्युक्ते ज्ञाता इति अर्थः। ज्ञानवान् यः जानाति सोऽपि चैतन्यरूपः। यद् ज्ञानं तदपि चैतन्यरूपं, यः विषयः तदपि चैतन्यरूपं, सर्वमपि चैतन्यरूपमेव। एकमेवाद्वितीयम् इति मतं तथैव संरक्ष्य तस्य विरोधं विना इमाः सर्वाः अपि प्रक्रियाः निरूपणीयाः इति। अत्र चैतन्यस्य स्वरूपम् एतादृशरीत्या अस्माभिः अत्र एतेन प्रमाणेन अस्माभिः वेदांत प्रक्रियानुसारेण निरूपितम् अस्ति। इदानीम् एतादृशं यत् व्याप्तं चैतन्यम् अस्ति तत् चैतन्यं स्वानुभववेद्यं कर्तुम् उपनिषत्सु प्रवृत्तिः दृष्टा। पूर्वम् अस्माभिः या उपनिषत् दृष्टा तत्र एतादृशस्य चैतन्यस्य प्राप्त्यै प्रयत्नः कृतः तेन बालकेन नचिकेतसा इति वयं दृष्टवन्तः। इदानीं कश्चन संक्षेपः एत पठितस्य उपनिषदः पठितायाः उपनिषदः कञ्चन संक्षेपं वयं कुर्मः। प्रकाशी तद् अपरं स्लैड् भवान् आरम्भं करोतु। उपनिषत् सारः। उपनिषदां यः सारः अस्ति सः सारः इदानीम् उच्यते, संक्षेपतः उच्यते। परमं लक्ष्यं ये काङ्क्षन्ते तादृशाः जनाः ये सन्ति तेभ्यः एषा उपनिषत् दीपस्तम्भायते इत्येव वक्तव्यम्। तेषु विद्यमानाः केचन गुणाः नचिकेतसः द्वारा आविष्क्रियन्ते। अत्र वयं यद् दृष्टवन्तः नचिकेतसः केचन प्रमुखाः गुणाः। प्रथमः गुणो नाम श्रद्धा। केवलं विश्वासः न, तत्र तत्कार्यं साधयितुं तेन स्थापिता श्रद्धा। सा श्रद्धा अनया उपनिषदा प्रतिपादिता वर्तते। श्रद्धा इत्यस्य अर्थमपि वर्णयति शास्त्रस्य गुरुवाक्यस्य सत्यबुद्ध्यवधारणा। मया एतद् कार्यान्वितं करणीयम् इति यः दृढविश्वासः सा श्रद्धा। श्रद्धावान् पुरुषः आसीत् सः बालकः। स्वयमपि सः स्वस्य श्रद्धां ज्ञातवान्। श्रद्धानाय मह्यम् इत्येव सः वदति। अतः भवान् कृपया एतत् ज्ञानं माम् उपदिशतु इति सः श्रद्धानाय मह्यम् इत्येव सः उक्तवान्। श्रद्धायुक्तः लक्ष्यं स्वीकृतं व्यवहारपथं कथञ्चित् आनयति। यतः तेन तद् स्वीकृतमस्ति तद् व्यर्थं न गच्छति। सः व्यवहारपथम् आनयति। यद् सः व्यवहारपथम् आनेतुं शक्नोति, यद् योग्यम् अस्ति तदेव सः काङ्क्षते। काङ्क्षमाणं कार्यं क्रियान्वितं च सः करोति। यमः यद् वदति तद् कर्तुमपि तस्य सामर्थ्यम् अस्ति इत्यपि सः जानाति। अत एव सन्तुष्टः यमः तस्मै एतत् ज्ञानोपदेशं कृतवान् इति वयं पश्यामः। प्रत्यवदत् इति स यद्यद् उक्तवान् तत्सर्वं पुनरुच्चारितवान् नचिकेताः। अपरः गुणः, यदा यमः धनादिप्रदर्शनेन प्रलोभनं कृतवान् तदा वास्तविकं सुखम् इत्युक्ते किम् इति अहं जानामि इति सः धैर्येण उक्तवान्। सः स्वस्य विषये सम्यक् जानाति। सः स्वविषये उत्तम अभिप्रायवान् इत्यपि एतत् तं दर्शयति। तत्र अन्य विषयः अपि चिन्तनीयः। स्वाभिमानः इत्यस्य अर्थः अहङ्कारः इति शब्देन सह सम्भ्रमः न कारणीयः।
अविद्यमानानां सामर्थ्यानाम् आनयनम् अहङ्कारः भवति अथवा स्व दौर्बल्यानाम् आवरणाय क्रियमाणः प्रयत्नः अहङ्काराय भवति। वस्तुतः तद् तस्य आत्मविश्वासः आत्मा अभिमानः आसीत्। आत्मा अभिमानः अन्यान् सगौरवं पश्यति, अहङ्कारः अन्यान् अवगणयति, अन्येषाम् अवगणनां कर्तुम् अहङ्कारः प्रेरकः भवति। अतः सः बालकः तादृशम् आत्मविश्वासयुक्तः आत्माभिमानयुक्तः च आसीत् इत्यपि एकं गुणं वयं द्रष्टुं शक्तवन्तः। अग्रिमम् एकम् आसीत् तस्य गुणः, तत् वदामः चेत् ओपन्नेस् टु रियालिटी इति वक्तव्यम्। वास्तविकतायाः सम्मुखीकरणं। वाजश्रवसः नचिकेतसम् उक्तवान् गच्छ यमालयम् इति। तदा सः तेन कारणेन पितुः वाक्येन कुपितः कोपाविष्टः अभूत्वा क्रुद्धश्च अभूत्वा तां परिस्थितिं तथैव स्वीकृतवान्। तद्मात्रं न, तस्याः परिस्थितेः परिवर्तनं कर्तुमपि सः श्रमं न कृतवान्। या कापि परिस्थितिः भवतु, यः सत्यान्वेषी अस्ति सः सत्यान्वेषी कदापि विपरीतसन्दर्भेषु प्राप्तेषु अपि किं करोति इत्युक्ते स्थितिं परिवर्तयितुं न प्रयत्नं करोति। तद् कार्यं कथं साधनीयम् इति तदर्थं मनः अन्तर्मुखं कृत्वा तं सन्दर्भम् आत्मोद्धरणे उपकारिणं कारयेत् इति। वस्तुतः तद् तस्य कृते एकः अवरोधः आसीत्। तम् अवरोधमपि नचिकेताः सोपानीकृतवान्, यमस्यैव सम्मुखीकरणस्य साहसं कृतवान् इति एकं महत् अद्भुतम् एकम् अग्रिमं गुणं वयं तस्मिन् द्रष्टुं शक्नुमः। तस्मिन् लक्ष्यमार्गे यावत्सु कष्टेषु सत्स्वपि तत् सम्मुखीकरणस्य तस्य धैर्यं, सत्यस्य उपरि विद्यमान तस्य श्रद्धा, एतत् सर्वमपि एतत् गुणं दर्शयति। अन्तिमः कश्चन गुणः सर्वैः अनुसरणीयः गुणो नाम तस्य निस्पृहता। वास्तविकसत्यं यः अन्विष्यति सः तदानीं वास्तविकसत्य सुखभोगानां विषये स्पष्टतां प्राप्नुयात्। तदा एव सः सुखभोगेभ्यः कियत् प्राधान्यं दातव्यम् इति अवगच्छति। तदा एव सः लक्ष्यं प्राप्तुं शक्नोति। लोकः नाम कः, तत्र सुखसाधनानि कानि, तेभ्यः कियत् प्राधान्यं दातव्यम्, एतत् सर्वम् अपि सः सम्यक् ज्ञातवान्। यदा यमः सर्वाणि दुःखानि दत्तवान्, सर्वाणि सुखानि दत्तवान्, इमा रामाः सरथाः सतूर्याः यद्यपि सर्वं दत्तवान्, तथापि सर्वमपि विधूय यमेन दानाय प्रतिज्ञातं लौकिक सर्वं सुखं सर्वमपि विधूय लक्ष्यैकनिष्ठः आसीत्। सुखभोगानाम् अनित्यत्व विषये तस्य अत्यन्तं स्पष्टता आसीत् इत्यपि कश्चन गुणः। एवं तेन ये वृताः त्रयः वराः, तेषां विषयेपि यदि कञ्चित् दृष्टिपातं वयं कुर्मः तदा इदम् अवगन्तुं शक्नुमः। सः त्रीन् वरान् पृष्टवान्। तत्र अंशत्रयमस्ति। प्रथमे वरे स्पष्टतया सोपानतः लक्ष्यप्राप्तिः एव त्रिषु वरेषु अपि ज्ञायते। प्रथमः वरः कः? यदा अहं प्रतिगच्छामि तदा मम पिता मां सन्तोषेण स्वागतीकुर्यात्। अध्यात्मसाधना नाम लोकस्य विषयाः, समाजसम्बन्धाः सर्वे क्षेप्तव्याः, एतत् सर्वं तुच्छं करणीयम् इति नास्ति। लोकस्य सत्यं, समाजस्य बन्धः, एतत् सर्वमपि कथं स्वस्य कार्याय अनुकूलं करणीयम् इति एकमपि सः ज्ञातवान्। प्रथमेन वरेण पिता तं स्वीकुर्यात्, कुटुम्बे उत्तमं सामञ्जस्यम् अपेक्षितम् इत्येतत् प्रथमं वरः बोधयति। द्वितीयः वरः आसीत् यागविषये आसीत्। यागानां द्वारा वयं प्रकृत्या सह सम्बद्धाः भवामः। काङ्क्षितानि कार्याणि सर्वाणि, अभीष्टं सर्वमपि वयं प्रकृतेः वयं साधयामः। अतः प्रकृतेः अनुसरणं, प्रकृतिजीवनं, प्रकृतिसम्बद्धत्वं च वयं तस्य द्वितीयेन वरेण अवगन्तुं शक्नुमः। तृतीयः वरः आसीत्
वास्तविकं सत्यम्, अध्यात्म सत्यं, मरणं तद् विषये सः ज्ञातुम् इष्टवान्। अतः समाजेन सह प्रकृत्या सह च उत्तमं सम्बन्धं रक्षन्तः एव वयं कर्तुं शक्नुमः इति बोधयति एतत् वरत्रयम् अस्माकं सर्वेषामपि अध्यात्ममार्गगानां सर्वेषामपि मार्गदर्शकम् अस्ति एतत् कार्यम् इति उक्त्वा अग्रे अग्रिमेषु क्षणेषु अग्रिमवल्लीषु विद्यमानाः केचन विषयाः के विषयाः उक्ताः इति कदाचित् अस्माकम् आकाङ्क्षा स्यात्। अतः संक्षेपेण उच्यते। तत्र जीवनस्य धाराद्वयम् इति तत्र निरूपितमस्ति। श्रेयो मार्गः, प्रेयो मार्गः। अन्यच्छ्रेयः अन्यदुतैव प्रेयः, ते उभे नानार्थे पुरुषं सिनीतः। मनुष्यस्य पुरतः एतद्वयमपि आगच्छति। मनुष्येण अभ्युदयार्थिना कः मार्गः चेतव्यः इति पृष्ट्वा श्रेयो मार्गस्य वैशिष्ट्यं बोधयति अग्रिमवल्ली। तत्र सः अग्रिमः विषयः अविद्या इति विद्या इति च विषयद्वयं वर्णितम्। अविद्यायां वर्तमानाः दन्द्रम्यमानाः पर्यन्ति मूढाः अन्धेनैव नीयमानाः ते सर्वे कष्टमनुभवन्ति। अतः एतत् ज्ञानबोधकं यत् चैतन्यं तस्य नाम गुरुः अस्ति। गुरोः उपसर्पणं करणीयं। तादृशः गुरुः अपि शिष्यः अपि द्वयोः सम्बन्धः कीदृशः। गुरुः अनन्यः स्यात् इति श्रवणायापि बहुभिर्यो न लभ्यः, शृण्वन्तोऽपि बहवो यन्न विद्युः, आश्चर्यो वक्ता इति गुरोः विषये वदति। न नरेण अवरेण प्रोक्तः, सुविज्ञेयः बहुधा चिन्त्यमानः, अनन्य प्रोक्ते। गुरुः कीदृशः स्यात् इत्युक्ते गुरुः अनन्यः स्यात्। अनन्यत्वं गुरोः लक्षणम् इति तस्मिन् अग्रिमे गुरोः लक्षणं वर्णितम् अस्ति। अग्रिमम् अध्यात्मयोगः। अध्यात्मयोगेन एव एषा गुहाहिता विद्या प्राप्यते। तं दुर्दर्शं गूढम् अनुप्रविष्टं गुहाहितं गह्वरेष्ठं पुराणम् अध्यात्मयोगाधिगमेन देवं मत्वा धीरो हर्षशोकौ जहाति। तदर्थं तेन करणीयमस्ति प्रणवध्यानम् इति। प्रणवध्यानस्य वैशिष्ट्यं वर्णयति अग्रिमः सः विषयः सः अस्ति। तत्पश्चात् यदि अग्रे गम्यते तदा गीतायां विद्यमानाः इव केचन सदृश मन्त्राः अत्रापि भवन्ति। वयं तानपि मन्त्रान् द्रष्टुं शक्नुमः। यथा न जायते म्रियते वा विपश्चित्, नायं कुतश्चिन्न बभूव कश्चित्। गीतायां समानतया आगच्छति। हन्ता चेन्मन्यते हन्तुं, हतश्चेन्मन्यते हतम्, उभौ तौ न विजानीतो नायं हन्ति न हन्यते। अशरीरं शरीरेषु अनवस्थेषु अवस्थितं, महान्तं विभुम् आत्मानं मत्वा धीरो न शोचति इति उक्त्वा कीदृशः एतत् ज्ञानं प्राप्तुम् अर्हति। मुमुक्षोः के गुणाः भवेयुः, के च गुणाः न भवेयुः। न विरतो दुश्चरितात्, न शान्तो न समाहितः इति वर्णितम्। अग्रिमे सप्तसु मन्त्रेषु रथरूपेण बहु प्रसिद्धा काचित् कल्पना कृता। वयं सर्वेपि श्रुतवन्तः एव तं मन्त्रम्। आत्मानं रथिनं विद्धि, शरीरं रथमेव तु। शरीरं रथः, आत्मा रथी, बुद्धिं तु सारथिं विद्धि, मनः प्रग्रहमेव च इति। इन्द्रियाणि हयानाहुः विषयांस्तेषु गोचरान्, आत्मेन्द्रिय मनोयुक्तं भोक्तेत्याहुर् मनीषिणः इति अत्र आत्मस्वरूपस्य वर्णनस्य प्रारम्भं करोति। अग्रिमेषु मन्त्रेषु तेषां वर्णनं श्लोकेषु क्रियते। तदनन्तरम् एकस्य अपेक्षया अन्यस्य परत्वमपि उक्तम्। इन्द्रियेभ्यः पराह्यर्थाः, अर्थेभ्यश्च परं मनः, मनसस्तु परा बुद्धिः, बुद्धेरात्मा महान् परः, महतः परम् अव्यक्तम्, अव्यक्तात् पुरुषः परः, पुरुषान्न परं किञ्चित्, सा काष्ठा सा परा गतिः इति आत्मस्वरूपस्य वर्णनं काष्ठा अस्ति, ततोपि पुनः अन्यत् नास्ति। तत्प्राप्त्यै उत्तिष्ठत जाग्रत प्राप्य वरान् निबोधत। क्षुरस्य धारा निहिता दुरत्यया, निशिता दुरत्यया, दुर्गम पथस्तत् कवयो वदन्ति।
इति उक्त्वा एतत् कुत्र पठनीयम् इत्युक्ते श्राद्धकाले वा ब्रह्मसदसि वा य इमं परमं गुह्यं श्रावयेत् ब्रह्म संसदि प्रयत श्राद्धकाले वा तद् आनन्त्याय कल्पते, सः आनन्त्यं प्राप्तुं शक्नोति इति अस्याः विद्यायाः वैशिष्ट्यं वर्णयित्वा अग्रिम अध्याये अंगुष्ठमात्र पुरुष विद्या इति अग्रिमस्य अध्यायस्य विषयः ज्योतिरिव अधूमकः इत्यपि तत्र एतस्य स्वरूपं कीदृशम् आत्मस्वरूपम् अंगुष्ठमात्र पुरुषः कुत्र विद्यते शरीरे यद् वयं हार्ट् ब्लड पंपिंग हार्ट इति चिन्तयामः तत् न तत्र शरीरे लोकेट् कृतमस्ति आत्मस्वरूपं हृदये निहितं तद् कुत्र अस्ति तस्य सैज़् किम् इत्यादि विवरणं तस्मिन् अंगुष्ठमात्र पुरुष विद्या इति विषये निरूपितमस्ति। सः एकः विषयः तत्र प्रसिद्धः एकः विषयः। तत्र एषः एकः उत्तमः आत्मस्वरूप वर्णनात्मकः कश्चन श्लोकः पूजा समयेष्वपि अस्माभिः उपयुज्यते। हंसः शुचिषत् वसुरन्तरिक्षसत् होता वेदिषद् अतिथिर्दुरोणसत् नृषद् वरसद् ऋतसद् व्योमसद् अब्जा गोजा ऋतजा अद्रिजा ऋतं बृहत् एतद् आत्मस्वरूपं कीदृशमस्ति इति अनेन एकेन मन्त्रेण तस्य पूर्णतया स्वरूपं वर्णितम् अस्ति। एतदस्ति हंसः। एषः कीदृश स्वरूपयुक्तः अस्ति इत्युक्ते हंसः अस्ति। हंसः अग्रे गच्छतु प्रकाश। सर्वगः एतत् कीदृशम् अस्ति? शुचिषद् शुद्धे आकाशे सूर्यरूपेण भासमानः। वसुः वासनात् सर्वाधारः। अंतरिक्षसद् आकाशे वायुरूपेण विद्यमानः। होता अग्निरूपेण भासमानः। वेदिषद् भूमौ विद्यमानः। अतिथिः अतिथिरूपेण विद्यमान। यथा वयं पूर्वं दृष्टवन्तः अतिथिः आगच्छति चेत् सः अपि ब्रह्म एव इति वर्णयति। अतिथिरूपेण विद्यमानः। दुरोणसत् दुरोणं नाम गृहं गृहे विद्यमानः। नृषद् मनुष्येषु विद्यमानः विद्यमानं सर्वं। वरसद् वराः देवाः देवेषु सीदति। ऋतसत् सत्ये विद्यमानः। व्योमसद् आकाशे विद्यमानः। अब्जा जले विद्यमानाः सर्वे जन्तवः सर्वेपि। गोजा पृथिव्यां व्रीह्यादिरूपेण विद्यमानः। ऋतजा यज्ञांगरूपेण विद्यमानं सर्वं कार्यम्। अद्रिजा पर्वते नद्यादिरूपेण जायमानाः। ऋतम् अवितथ स्वभावः सत्यस्वरूपः। बृहत् महान् इति यद्यद् दृश्यमानमस्ति तत् सर्वमपि नदी आकाशः मनुष्यः भूमिः सर्वमपि आत्मस्वरूपमेव इति अस्माभिः द्रष्टुं पठनीयम्। सर्वम् आत्म अस्ति इति एषा उपनिषत् अग्रिमे अस्मिन् उत्तमे मन्त्रे एतत् निरूपणं करोति। चैतन्यस्वरूपमेव अत्र सर्वत्र विद्यमानम् इति उक्त्वा य एष सुप्तेषु कथमस्ति आत्मस्वरूपं? कामं कामं पुरुषो निर्विमाणः तदेव शुक्रं तद्ब्रह्म तदेवामृतमुच्यते तदेतद्वै तत् इति उक्त्वा संसार वृक्ष कल्पना काचित् भगवद्गीतायां या कृता समाना काचित् कल्पना संसार विषयेपि क्रियते। यतः दृश्य स्वरूपस्य ज्ञानं विना आत्मस्वरूपं पूर्णं न भवति। अतः संसारो नाम कश्चन वृक्षः ऊर्ध्वमूलो अवाक्शाखः येषोऽश्वत्थः सनातनः तदेव शुक्रं तद्ब्रह्म तदेवामृतमुच्यते तस्मिन् लोकाश्रिताः सर्वे तदुनात्येति कश्चन एतद्वै तत्। एषेव अत्रत्य महामन्त्रः।
महावाक्यं यदत्र उपदिष्टं एतद्वै तत् यद् गीतायाम् ऊर्ध्वमूलम् अधशाखम् अश्वत्थं प्राहुरव्ययम् इति 15 अध्याये वर्णितं समानवर्णनम् अत्र अस्याम् उपनिषदि वयं प्राप्तुं शक्नुमः। अन्तिमे वदति यः एतम् आत्मानम् अस्ति इति उपलभते सः तत्त्वभावेन एतत् आत्मतत्त्वं जानाति। अस्तीत्येव उपलब्धव्यः तत्त्वभावेन चोभयोः अस्तीत्येव उपलब्धस्य तत्त्वभावः प्रसीदति। एतत् कृत्वा यः एवं विचारयति तस्य हृदयग्रन्थिः छिद्यते। यदा सर्वे प्रभिद्यन्ते हृदयस्य इह ग्रन्थयः अथ मर्त्यो अमृतो भवति एतावद्धि अनुशासनम् इति अत्र ये एतद् पठन्ति ते तादृशम् आत्मस्वरूपं प्राप्तुं शक्नुवन्ति। अतः तत्र मुख्यम् एतत् कार्यमस्ति। एतस्य विषये निरन्तरं विचारणीयम्, एतस्य विषये निरन्तरम् अनुसन्धानं करणीयम्, निरन्तरम् एतस्य विषये कारणम् एतद् यद् ब्रह्मस्वरूपं वर्णितमस्ति तद् ब्रह्मस्वरूपम् अनुच्छिष्टम्। अन्य वेदाः पुराणानि षड् दर्शनानि सर्वाणि अपि उच्छिष्टानि, किन्तु एतदेकं ब्रह्मतत्त्वं मात्रम् अनुच्छिष्टमस्ति। अतः एकः उक्तवान् एकस्य पुत्रद्वयं ब्रह्मविद्यां प्राप्तुं पुत्रद्वयमपि सः आचार्यस्य समीपं प्रेषयति। केभ्यश्चित् वर्षेभ्यः परं यदा प्रत्यागच्छति तदा पिता पृष्टवान् पुत्रौ भवन्तौ किम् अधीतवन्तौ, तदा कियत् ब्रह्मज्ञानं प्राप्तम् इति ज्ञातुं पृष्टवान्। तदा ज्येष्ठपुत्रः सर्वं वदतु इति यदा उक्तवान् तदा सः वेदान् उक्तवान्, श्लोकान् उक्तवान्, ब्रह्म विषये निरूपणं कर्तुं प्रयत्नं कृतवान्। तदा पिता मौनी आसीत्। तदा द्वितीयपुत्रं दृष्टवान्। द्वितीयपुत्रः मौनम् अवाङ्मुखः भूत्वा शान्ततया आसीत्। तस्य मुखात् किञ्चिदपि न निर्गच्छति स्म। तदा सः उक्तवान्, पुत्रक भवान् एव ब्रह्म विषये किञ्चित् वा ज्ञातवान् अस्ति। यतः ब्रह्म इति यद् स्वरूपमस्ति तत् अनिर्वचनीयं स्वरूपम्। ये ब्रह्म विषये ज्ञातवन्तः इति चिन्तयन्ति तेपि अल्पमेव तद्विषये ज्ञातवन्तः भवन्ति। ब्रह्मस्वरूपं मनोवाक् अगोचरमस्ति। अतः तद् ब्रह्मस्वरूपं वर्णयितुं एषा श्रुतिः प्रवृत्ता अस्ति। उपनिषदपि पूर्णतया वर्णयितुं न शक्नोति। उपनिषदपि युक्तिः प्रदर्शयति। वयं विचारं कृत्वा अस्मदधीनं कर्तुं शक्नुमः। सत्यस्य अन्वेषणम् अस्माभिः करणीयम् अस्ति। तदर्थं श्रुतिः अन्य अनुकूलप्रक्रियाः एताः सर्वाः अपि उपयुज्य अन्ततो गत्वा अस्माभिः प्राप्तव्यं यत् सत्यमस्ति तद् सत्यम् अस्माभिः साधनीयं। न केवल तर्कविचारेण किमपि न सिद्ध्यति। अन्ततो गत्वा एतद् ज्ञानं तु सर्वैः प्राप्तव्यम् इत्येव अस्ति। तदर्थं श्रुतिमाता करुणया एतादृश उपनिषदां दानं कृतवती। तस्य अनुसन्धानं कर्तुं वयं गत 7 दिनेषु प्रयत्नं कृतवन्तः। तत्र अहमपि यथामति किञ्चित् विवरणं कर्तुं प्रयत्नं कृतवान्। तत्र दोषाः स्खलनानि मदधीनाः स्युरेव। अतः तत्सर्वं क्षन्तव्यम्। इतः कश्चन सारः अस्ति चेत् सारोऽयं ग्राह्यः इति एतावदेव उक्त्वा मम वचनानि अत्र ईश्वरस्य पादयोः समर्पयामि। सर्वेभ्यो धन्यवादाः। नमस्काराः।